पूर्वोक्त एवं गुणविशेषणविशिष्टायामस्यां शुभतिथौ भगवद्भागवताचार्यकैङ्कर्यरूपेण प्रातः सन्ध्यावन्दन उपस्थानं करिष्ये। उत्तमे शिखरे देवि भूम्यां पर्वतमूर्धनि ब्राह्मणेभ्योऽभ्यनुज्ञानं गच्छ देवि यथा सुखम्। ॐ मित्रस्य चर्षणी धृतश्रवो देवस्य सानसिं सत्यं चित्रश्रवस्तमम् मित्रो जनान् यातयति प्रजानन्मित्रो दाधार पृथिवीमुतद्याम् मित्रः कृष्टीरनिमिषाभिचष्टे सत्याय हव्यं घृतवद्विधेम प्रसमित्रमर्तो अस्तु प्रयस्वानुयस्त आदित्य शिक्षति व्रतेन न हन्यते न चीयते त्वोतो नैनमगुंहो अश्नोत्यन्तितो न दूरात्। संध्यायै नमः, सावित्र्यै नमः, गायत्र्यै नमः, सरस्वत्यै नमः, सर्वाभ्यो देवताभ्यो नमः, कामोकारिषीन्मञ्जुरकारिषीन् नमो नमः। प्राच्यै दिशे नमः, दक्षिणायै दिशे नमः, प्रतीच्यै दिशे नमः, उदीच्यै दिशे नमः, ऊर्ध्वाय नमः, अधराय नमः, अन्तरिक्षाय नमः, भूम्यै नमः। ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुर्धृतशङ्खचक्रः शङ्खचक्रगदापाणे द्वारकानिलयाच्युत गोविन्द पुण्डरीकाक्ष रक्ष मां शरणागतम्।